श्री गुरुभ्यो नमः। गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति परिभाषायाः द्वितीयं पाठनाधिवेशनम्। इदानीं गौणशब्दस्य उदाहरणम् इतः पूर्वं प्रस्तोतुम् आरब्धम्। यथा गोशब्दस्य बाहिकः अर्थः। बाहिकः नाम तत्र बहिर्भूतः, तत्र शिष्ट व्यवहारेभ्यः बहिर्भूतः बाहिकः। बाहिकः गौः इत्युच्यते। एवञ्च गोशब्दस्य बाहिकः अर्थः कीदृशः इत्युक्ते इति पृष्टे गौणः शब्दः सः। गौणः अर्थः गौः इति शब्दः अपि तत्र गौणः। किन्निमित्तकः सः शब्दः बाहिके प्रवृत्तः, किन्निमित्तकः सन् प्रवृत्तः इति पृष्टे जाड्यादिगुणनिमित्तकः। तत्र बाहिके ये जाड्यादयः गुणाः सन्ति तादृशगुणात् एवञ्च गुणान् निमित्तीकृत्य हेतौ तत्र पञ्चमी गुणान् निमित्तीकृत्य अयं शब्दोऽपि तत्र प्रवृत्तः। तदनन्तरम् अप्रसिद्धश्च संज्ञादिः तद्गुण आरोपादेव बुध्यते अन्यः कश्चन विषयः। इदानीं गौणः नाम अप्रसिद्धः, अप्रसिद्धः अपि शब्दः गौणः इत्युच्यते। सोऽपि गौणः इति स्वीकर्तुं शक्यते वा? स्वीकर्तुं शक्यते, अप्रसिद्धः अपि शब्दः। उदाहरणम्, इदानीम् आधुनिकस्य कस्यचित् शिशोः रामः इति नाम क्रियते। तर्हि प्रसिद्धदाशरथिपरः रामशब्दः मुख्यः। एतत् शिशुपरः रामशब्दः गौणः एवं वक्तुं शक्नुमः किल। तर्हि अत्र गुणात् आगतः गौणः इति तादृश लक्षणम् अस्ति वा? अत्र तावत् प्रसिद्धः अप्रसिद्धः इत्युक्ते तत्र प्रसिद्धः रामः तावत् दाशरथिः, अप्रसिद्धः रामः तावत् अयम्। एवञ्च प्रसिद्धः मुख्यः इत्युच्यते, अप्रसिद्धः गौणः इत्युच्यते। एवञ्च गौणशब्दस्य गुणात् आगतः गौणः इत्येवमेव लक्षणं वक्तव्यम् इति न किल निर्बन्धः इति पृच्छति कश्चन। तं प्रति वदति न, यत्र अप्रसिद्धः शब्दः तत्र अपि प्रसिद्धे ये गुणाः ते गुणाः आरोप्यन्ते एव। उदाहरणार्थं यदा शिशुः जातः तदानीं तस्य पुत्रः किम् इच्छति इत्युक्ते प्रसिद्धः दाशरथिः विद्यते किल, तत्र ये सद्गुणाः आसन् ते गुणाः सर्वेपि स्वस्य शिशौ अपि भवन्ति अथवा स्वस्य शिशौ अपि भवेयुः इति तान् गुणान् आरोपयित्वा एवञ्च तत्र यः रामशब्दः प्रवृत्तः तं रामशब्दम् अत्र प्रयुङ्क्ते। अतः अप्रसिद्धशब्दविषये अपि अप्रसिद्धसंज्ञादिविषये अपि प्रसिद्धपदार्थनिष्ठगुणाः अप्रसिद्धे अर्थे आरोप्यन्ते एव। एवञ्च आरोपितगुणान् आदाय एव सः प्रसिद्धः शब्दोऽपि प्रवर्तते। एवञ्च अप्रसिद्धशब्दः अपि गुणादागतः एव इति तद्वदति। अप्रसिद्धश्च संज्ञादिरपि तद्गुण आरोपादेव बुध्यते। एतावत्पर्यन्तं गौणशब्दस्य अर्थः वर्णितः। तदनन्तरं मुख्य इत्यस्य मुखमिव प्रधानत्वात् मुख्यः प्रथमः इत्यर्थः। मुख्यशब्दः नाम यः प्रथमः अस्ति इत्युक्ते वस्तुतः सः शब्दः प्रप्रथमं यत्र सङ्केतितः तत्परः शब्दः प्रथमः मुख्यः। रामशब्दः वस्तुतः कुत्र सङ्केतितः? दशरथपुत्रे सङ्केतितः। अतः दशरथपुत्रपरः रामशब्दः प्रथमः मुख्यः। गोशब्दः कुत्र सङ्केतितः? चतुष्पात् पशौ एव सङ्केतितः। एवञ्च चतुष्पात् पशुपरः गोशब्दः मुख्यः। मुखम् इव मुख्यं, मुखं यथा वा प्रधानं विद्यते तद्वत् यत् प्रधानं विद्यते तत् प्रधानं। प्रधानं नाम प्रथमं। मुखमिव प्रधानत्वात् मुख्यः प्रथमः इत्यर्थः। ततः अन्यः गौणे हि अर्थे शब्दः प्रयुज्यमानः मुख्यार्थारोपेण प्रवर्तते इत्युक्ते गौणे अर्थे यदा एकः मुख्यः शब्दः प्रवर्तते
तदानीं मुख्यार्थ आरोपं कृत्वा एव प्रवर्तते सर्वत्र। अस्माभिः उक्तं दृष्टम्। इदानीं बाहिकः विद्यते, सः गौः इत्युच्यते। किमर्थम् इत्युक्ते प्रसिद्धः मुख्यः यः अर्थः इत्युक्ते पशुरूपः अर्थः तद्गुण तादृशचतुष्पात् पशुनिष्ठगुणाः ये जाड्य मान्द्यादयः तेषां गुणानाम् आरोपेण ते गुणाः कुत्र आरोप्यन्ते? एतस्मिन्नपि आरोप्यन्ते। किमर्थम् आरोप्यन्ते इत्युक्ते तत्सदृशगुणाः सन्ति। इत्युक्ते गोनिष्ठमान्द्यसदृशमान्द्यम् अस्मिन् अस्ति, गोनिष्ठजाड्यसदृशं जाड्यम् अस्मिन् अस्ति, एवञ्च गोनिष्ठगोत्वम् आरोप्यते। तद्वदति गौणे हि अर्थे शब्दः प्रयुज्यमानः कथं प्रवर्तते इत्युक्ते मुख्यार्थ आरोपेण प्रवर्तते। एवञ्च अत्र अप्रसिद्धत्वं गौणलाक्षणिकत्वं च अत्र गौणत्वं। गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इत्यत्र गौणशब्देन कः ग्राह्यः इत्युक्ते द्विविधोऽपि गौणः। तत्र प्रथमः गौणः कः इत्युक्ते गौर्बाहिकः इत्यादिषु दृश्यमान गौः इति इत्यादि शब्दाः। द्वितीयः अप्रसिद्धः नाम रामः इत्यादि शब्दाः। इत्युक्ते तत्र अप्रसिद्धत्वात् गौणः, तत्र गौणलाक्षणिकत्वात् गौणः। गौणलाक्षणिकः इत्युक्ते सदृशगुणाः सन्ति इति कारणात् शब्दः लक्षणया तत्र प्रवृत्तम् इति तात्पर्यं। गौः इति शब्दस्य बाहिकः कथम् अर्थः भवति इत्युक्ते लक्षणया। किं कारणम् इत्युक्ते तत्र गुणाः सन्ति इति कारणात्। गौणे हि अर्थे एवञ्च अप्रसिद्धत्वं गौणलाक्षणिकत्वं च अत्र गौणत्वम्, एतादृशगौणत्वम् अत्र। प्रियत्रयाणाम् इत्यादौ त्रयादेशः भवत्येव। तेन प्रियत्रयाणाम् इत्यादौ त्रयादेशः भवत्येव। एतेन किं भवति इत्युक्ते गौणशब्दस्य अन्यः कश्चन अर्थः अप्रधानः। अप्रधानः नाम कीदृशः इत्युक्ते अप्रसिद्धत्वात् अप्रधानः इति तादृशगुणशब्दः। अन्यद् वदामि, गुणः नाम विशेषणम् उच्यते। विशेषणं नाम द्वयोः अर्थयोः मध्ये एकः अर्थः अप्रधानः भवति, अन्यः अर्थः प्रधानः भवति। एवञ्च प्रधानं प्रति अयमर्थः तावत् कथं भवति? गौणः भवति। एवञ्च विशेषणस्य गौणम् इति नाम अस्ति। गौणः शब्दः अत्र न गृह्यते। अत्र गौणशब्देन कः गृह्यते? तत्र गुणात् हेतोः यः शब्दः अन्यत्र प्रवृत्तः गौणलाक्षणिकः स एव अत्र गौणशब्देन ग्राह्यः। अप्रसिद्धत्वात् यः गौणः विद्यते स एव गौणत्वेन ग्राह्यः इति एवं रीत्या अत्र स्वीकर्तव्यं। तेन किं भवति? प्रियत्रयाणाम्। इदानीं तत्र प्रियत्रयाणाम् इति एकः शब्दः। तत्र प्रियाः त्रयः येषां ते प्रियत्रयाः, तेषां प्रियत्रयाणाम् इति विद्यते। तत्र केचन अध्यापकाः सन्ति, तेषां तावत् त्रयः शिष्याः अत्यन्तं प्रियाः। तर्हि प्रियाः त्रयः इत्युक्ते त्रयः माणवकाः येषाम् अध्यापकानां तेषां सर्वेषां 10 अध्यापकाः सन्ति इति स्वीकुर्वन्तु। एतेषां 10 अध्यापकानामपि एते त्रयः छात्राः प्रियाः। तर्हि ते सर्वेपि अध्यापकाः कथं वक्तव्याः? प्रियत्रयाः, तेषां प्रियत्रयाणाम् इति भवति। तत्र कश्चन संशयः प्रियत्रयाणाम् इति। तत्र प्रातिपदिकं तावत् प्रियत्री इति एव किल भवति। त्री इत्येव प्रियाः त्रयः येषां ते प्रियत्रयाः इति यद्यपि प्रथमा बहुवचने प्रियत्रयाः इति उच्यन्ते, तथापि तत्र प्रातिपदिकं किम् इत्युक्ते प्रियत्री इत्येव प्रातिपदिकं। प्रियत्री तत्र प्रियत्री इति शब्दात् इति प्रातिपदिकात् षष्ठी बहुवचनम् आम् इति। प्रियत्री आम्। तदानीं नुडागमः भवति। तदानीं त्रयस्त्रयः इत्यनेन त्री इत्यस्य त्रयादेशः कर्तव्यः। त्री इत्यस्य त्रय आदेशः। तदानीं त्री इत्यस्य त्रय आदेशे कृते प्रियत्रय नामी दीर्घः प्रियत्रयाणां नत्वम् एतत् सर्वं भवतु। इदानीं कः प्रश्नः इत्युक्ते त्रयस्त्रयः इति विधिसूत्रं विद्यते किल? आम्।
तत्र त्रेः इति त्रिशब्दः निर्दिष्टः किल आम् एवञ्च तस्य वाच्यत्वेन कः ग्राह्यः सार्थकः त्रिशब्दः ग्राह्यः अर्थवद्ग्रहणे नानर्थकस्य निरर्थकः त्रिशब्दः न ग्राह्यः सार्थकः त्रिशब्दः ग्राह्यः एकः विषयः किञ्च मुख्यार्थविशिष्टः मुख्यार्थविशिष्टः एव सार्थकः मुख्यार्थविशिष्टः सन्नेव सार्थकः शब्दः ग्राह्यः न तु गौणार्थविशिष्टः एवं किल आम् तर्हि त्रिशब्दस्य मुख्य अर्थः कः इत्युक्ते प्रियाः त्रयः इति उक्तवन्तः किल ते छात्राः एव त्रिशब्दस्य मुख्यभूताः अर्थाः प्रियाः त्रयः येषां ते प्रियत्री इति अध्यापकान् वयं वदामः किल तत्र तावत् त्रिशब्दः अप्रधानः कथम् अप्रधानः इत्युक्ते प्रियत्री इति समुदायस्य कः अर्थः नाम येषाम् अध्यापकानां त्रयः छात्राः प्रियाः ते इति इदं प्रियत्री इति प्रातिपदिकम् अध्यापकपरं तर्हि प्रियत्री इति समुदायस्य मुख्यार्थः कः इत्युक्ते अध्यापकाः एव तत्र प्रियत्री इति एकदेशः त्रि इति विद्यते किल तत्र त्रिशब्दस्य अर्थः शिष्याः तर्हि किं जातं प्रियत्री इति समुदायार्थं प्रति समुदायार्थः तावत् अध्यापकाः प्रियत्री इति समुदायार्थं प्रति त्रिशब्दस्य अर्थभूताः मानवकाः अप्रधानाः तर्हि प्रियत्री आम् इत्यत्र विद्यमानः त्रिशब्दः अप्रधानार्थकत्रिशब्दः मुख्यार्थविशिष्टत्रिशब्दः नास्ति गौणार्थविशिष्टत्रिशब्दः कश्चन पृच्छति एवं चिन्तयति सः किं चिन्तितवान् गौणः नाम अप्रधानः इति मनसि निधाय सः पृच्छति अप्रधानः एव किल तर्हि अस्य प्रियत्री इत्यत्र विद्यमानस्य त्रिशब्दस्य त्रयस्त्रयः इति विद्यमानत्रिशब्देन अस्य ग्रहणं न भवति इत्युक्ते अस्य त्रि प्रकृते विद्यमानस्य प्रियत्री इत्यत्र विद्यमानस्य त्रिशब्दस्य त्रयादेशः न भवति यदि न भवति तर्हि प्रियत्रयाणाम् इति तावत् रूपमेव न भवति किल एवञ्च गौणमुख्यपरिभाषा यदि स्वीक्रियते तर्हि दोषः किल इति कश्चन पृच्छति तं प्रतिवदति नागेशः न अत्र परिभाषायां गौणः नाम कः गृह्यते इत्युक्ते पूर्वम् उक्तवत् गौणलाक्षणिकः अप्रसिद्धगौणः इति एतदुभयमेव गृह्यते तत्र विशेषणं तत्र सामान्य अप्रधानं गौणमिति लोके उच्यते किल तादृशगौणत्वम् अत्र नाङ्गीक्रियते इत्युक्ते प्रियत्री इत्यत्र त्रिशब्देन यः अर्थः उच्यते मानवकाः उच्यन्ते तेषां समुदायार्थं प्रति यद्यपि गौणत्वम् इत्युक्ते अप्रधानत्वं तथापि गुणात् आगतः गौणः इति वत् इत्युक्ते बाहिकं दृष्ट्वा गोशब्दः बाहिकविषये प्रवर्तते किल तद्वत् अयं गौणः न प्रियत्री इत्यत्र विद्यमानत्रिशब्दः तद्वत् गौणः न प्रसिद्धदाशरथिपरः रामशब्दः यथा वा शिशौ प्रयुज्यते तद्वत् अप्रसिद्धपरः अपि न केवलं समुदायार्थं प्रति अयं विशेषणं भवति तावदेव एवञ्च अत्र परिभाषायां विशेषणं गौणमिति लोके स्वीक्रियते किल तादृशगौणम् अत्र परिभाषायां नाश्रीयते अत्र गौण इत्युक्ते अप्रसिद्ध तत्र गौणलाक्षणिकरूपगौणं अनन्तरं तावत् अप्रसिद्धरूपगौणम् इति एतदुभयमेव गृह्यते अप्रधानरूपं विशेषणरूपं गौणं तावत् गौणत्वेन न गृह्यते एवञ्च गौणमुख्यपरिभाषा तत्र न प्रवर्तते केनापि प्रकारेण प्रियत्री इत्यत्र त्रिशब्दः सार्थकः एव इति कृत्वा तत्र त्रयादेशः प्रवर्तते एव एवञ्च प्रियत्रयाणाम् इति रूपं सिद्ध्यत्येव तेन इत्युक्ते गौणशब्दस्य एवं द्वावेव अर्थौ इति स्वीकारात् एतादृशौ द्वावेव अर्थौ इति स्वीकारात् प्रियत्रयाणाम् इत्यादौ त्रयादेशः भवत्येव तत्र त्रिशब्दार्थस्य तत्र इत्युक्ते प्रियत्री इत्यत्र त्रिशब्दार्थस्य त्रिशब्द अर्थभूतस्य अस्माकं रीत्या त्रयः छात्राः सन्ति किल ते एव त्रिशब्द अर्थभूताः त्रिशब्दार्थस्य इतरविशेषणत्वेपि इत्युक्ते प्रियत्री इति समुदायार्थः कः इत्युक्ते अध्यापकाः
अध्यापकान् प्रति एते त्रयः छात्राः विशेषणीभूताः विशेषणत्वे अपि उक्तरूपगौणत्व अभावात् अस्माभिः अत्र गौणत्वस्य किं यादृशं लक्षणम् उक्तं तादृशं गौणत्वम् अत्र नास्ति इति कारणात् अत्र गौणः एव शब्दः न एतद्रीत्या इति स्वीकर्तव्यम्। एवञ्च परिभाषा न प्रवर्तते, एवञ्च तत्र कार्यं भवत्येव। समाप्तः। किंच अयं न्यायः न प्रातिपदिककार्ये किन्तु उपात्तं विशिष्य अर्थोपस्थापकं विशिष्टरूपं यत्र तादृशपदकार्ये एव। इयं परिभाषा कुत्र प्रवर्तते इति पृष्ठे वदति प्रातिपदिककार्ये न प्रवर्तते। इत्युक्ते प्रातिपदिकम् उद्दिश्य अस्माकं शास्त्रे व्याकरणशास्त्रे केचन विधीयन्ते। प्रातिपदिकं केवलं प्रातिपदिकम् उद्दिश्य यद्यत् कार्यं विधीयते तत्र गौणमुख्यपरिभाषा न प्रवर्तते इति एकः विषयः। किंच यत्र सूत्रे तावत् शब्दः गृहीतः किंच अनुपूर्वी विशिष्टः शब्दः गृहीतः स्यात्। अनुपूर्वी विशिष्टशब्दः इत्युक्ते तत्र सामान्यतया वर्णः निर्दिष्टः न स्यात्। सामान्यतया अनेक शब्दवाचकः प्रातिपदिकात् इति एतत् तावत् विशिष्टरूप उपादानं न स्वीक्रियते। यतः प्रातिपदिकशब्दात् अन्ये बहवः शब्दाः निर्दिश्यन्ते। प्रातिपदिक इति एतादृशशब्दः न निर्दिश्यते। एतत् भिन्नाः अपि शब्दाः निर्दिश्यन्ते। एवञ्च यस्य शब्दविशेषस्य कार्यम् इष्टं स एव शब्दविशेषः अनुपूर्वी विशिष्टः सन् गृहीतः स्यात्, उपात्तः स्यात्, उच्चरितः स्यात् सूत्रे। तादृशसूत्रे एव किंच तच्च कार्यं पदकार्यं स्यात्, प्रातिपदिककार्यं न स्यात्। तदा एव इयं परिभाषा प्रवर्तते इति विषयद्वयं ज्ञेयं। किंच अयं न्यायः न प्रातिपदिककार्ये किन्तु कुत्र प्रवर्तते? उपात्तं विशिष्टरूपं। विशिष्टरूपं यत्र उपात्तं, केवलं रूपम् उपात्तम् इति न, विशिष्टरूपम्। अनुपूर्वी विशिष्टः कश्चन शब्दः, यस्य शब्दस्य विषये कार्यम् इष्टं सः शब्दः उपात्तः स्यात्। उपात्तं विशिष्टरूपं किंच विशिष्य अर्थोपस्थापकं। विशेषेण कस्यचित् अर्थस्य उपस्थापकः स्यात् सः शब्दः। पश्यन्तु, प्रातिपदिकात् इति विद्यते सूत्रे। तत्रापि प्रातिपदिकात् इति अनुपूर्वी विशिष्टः एव शब्दः, वर्णनिर्देशः नास्ति। तथापि प्रातिपदिकात् इति शब्देन विशेषेण कस्यचिदिव अर्थस्य उपस्थितिः न भवति, ज्ञानं न भवति। इदानीं तावत् गर्गादिभ्यः इति गर्गशब्दादि विशेषेण गर्गरूपस्य एकस्य महर्षेः उपस्थितिः भवति। परन्तु प्रातिपदिकात् इत्युक्ते प्रातिपदिकसंज्ञकानाम् अनेकेषां शब्दानां प्राप्तिः भवति, परन्तु एकस्यापि अर्थस्य प्राप्तिः न भवति। इत्युक्ते इयं परिभाषा कुत्र प्रवर्तते इति प्रश्ने यत्र सूत्रे येन सूत्रेण प्रातिपदिकं प्रति कार्यं न विधीयते अपितु पदं प्रत्येव कार्यं विधीयते, तत्रापि सूत्रे यदि सः शब्दः तत्र अनुपूर्वी विशिष्टत्वेन उपादीयते, किंच सः शब्दः विशेषेण कस्यचित् अर्थविशेषस्य उपस्थापकः स्यात्, बोधकः स्यात्, तादृशपदकार्ये एव इयं परिभाषा प्रवर्तते। का परिभाषा? गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति। किंचायं न्यायः न प्रातिपदिककार्ये किन्तु उपात्तं विशिष्यार्थोपस्थापकं विशिष्टरूपं यत्र तादृशपदकार्ये एव। किमर्थम् एवम् उच्यते इत्युक्ते तस्य कारणं वदति। परिनिष्ठितस्य पदान्तरसम्बन्धे हि गौर्बाहिकः इत्यादौ गौणत्वप्रतीतिः न तु प्रातिपदिकसंस्कारवेलायाम् इति अन्तरङ्गत्वात् जातसंस्कारबाध अयोगः प्रातिपदिककार्ये प्रवृत्त्यभावे बीजम्। किमर्थं? प्रातिपदिककार्यं प्रत्ययकार्यं पदकार्यम् इति बहुविधम् अस्ति व्याकरणे कार्याणि। प्रातिपदिकम् उद्दिश्य केवलं प्रातिपदिकम् उद्दिश्य यत् कश्चन विधीयते तर्हि तत् कार्यं तावत् प्रातिपदिककार्यं।
केवलं प्रत्ययम् उद्दिश्य यदि कश्चन विधीयते तर्हि तत् कार्यं प्रत्ययकार्यं। समुदायं पदमुद्दिश्य यदि किञ्चित् विधीयते तर्हि तत्सर्वं पदकार्यम्। एवम् अस्माभिः ज्ञेयम्। इदानीं प्रातिपदिककार्ये किमर्थम् इयं परिभाषा न प्रवर्तते? उदाहरणं गौर्बाहिकः इति विद्यते। तत्र पश्यतु, इदानीं पशुपरः अपि गौः इति शब्दः अस्ति, बाहिकपरः अपि गौः इति शब्दः अस्ति। पशुपरः यः गौः इति शब्दः तत्रापि गो इति प्रातिपदिकं सु इति प्रत्ययः गौः इति रूपं भवति। बाहिकपरः यः गौः शब्दः तत्रापि गो इति प्रातिपदिकं सु इति प्रत्ययः गौः इति रूपं समानमेव किल? तर्हि किमर्थं प्रातिपदिककार्ये किमपि न प्रवर्तते इति किमर्थम् उच्यते भवद्भिः इति चेत् वदति न पूर्वं मया किम् उक्तम्, इयं परिभाषा कदा प्रवर्तते इति पृष्टे तत्र गुणात् तत्र गौणशब्दस्य अर्थः अस्माभिः एवं वर्णितः, गुणात् आगतः गौणः। इदानीं पश्यन्तु, अनया परिभाषया किं बोध्यते? यदा तावत् द्वौ शब्दौ उपस्थितौ समानौ शब्दौ, इदानीं गौः गौः इति गौः इति गोशब्दद्वयम् आगतम्। एकः गोशब्दः तावत् मुख्यार्थविशिष्टः, अन्यः गोशब्दः गौणार्थविशिष्टः। उभावपि अर्थवन्तौ एव शब्दौ, उभयोः सार्थकयोः शब्दयोः मध्ये कतरः ग्राह्यः इति किल प्रश्नः? तदानीं मुख्यः एव ग्राह्यः इति अनया परिभाषया नियमः क्रियते। इदानीम् उभयोः प्राप्तिः कदा भवति इति त्वमेव चिन्तय। इत्युक्ते गौः बाहिकः इत्यत्र गौः इति शब्दः लाक्षणिकः, गौणलाक्षणिकः, गौणः अप्रधानः इति वयं वदामः। गौः चरति इत्यत्र विद्यमानगौः इति शब्दः तावत् मुख्यः इति वदामः। कथं वा अयं मुख्यशब्दः गौणार्थे कथं प्रयुज्यते, कदा प्रयुज्यते? श्रोता कथं वा एतत् जानाति? गौः चरति इत्यत्रापि गौः इत्येव, बाहिकपरः अपि शब्दः गौः इत्येव अस्ति। अयं मुख्यः अयं गौणः इति श्रोता कदा जानाति इत्युक्ते यदा एकं पदं तावत् परिनिष्ठितं भवति। इत्युक्ते गौः इति तत्पदं निष्पन्नं स्यात्, शास्त्रकार्यं सर्वं तत्र सञ्जातं स्यात्। गौः इति निष्पन्नं परिनिष्ठितं पदं यदा अन्येन पदेन साकं प्रयुज्यते, गौः चरति इत्युक्ते उभयोः पदार्थयोः गौः इति पदार्थस्य चरति इति पदार्थस्य च अन्वयः भवति। तत्र अन्वय उपपत्तिः भवति, तात्पर्य उपपत्तिः भवति। एवञ्च गौश्चरति इत्युक्ते चतुष्पाज्जन्तुकर्तृकचरणम् इत्येवं शाब्दबोधः भवति। साधु, परन्तु बाहिकं दृष्ट्वा गौः इति निर्दिशति। तदानीं पश्यति गौः इति शब्दः उच्चार्यते, शब्दस्य चतुष्पाज्जन्तुर अर्थः, अयं तावत् द्विपाद्विशिष्टः मनुष्यः सः अयं। तर्हि येनमुद्दिश्य कथं वा बाहिकशब्दः प्रयुज्यते? तर्हि तत्र अनुपपत्तिः भवति, अन्वय अनुपपत्तिः। अथवा गौर्बाहिकः इति बाहिकशब्देन साकं प्रयुज्यते, तदानीं गौः इति पदार्थस्य बाहिकः इति पदार्थस्य च अन्वयः न भवति। यदा अन्वयः न भवति तदानीमेव श्रोता किं निश्चिनोति? तस्य शक्यार्थः तावत् बाधितः भवति। एवञ्च लक्षणया अन्यः कर्थन अर्थः स्वीकर्तव्यः। एवञ्च गोनिष्ठ जाड्य मान्द्यादि सदृश जाड्य मान्द्यादि विशिष्टः अन्यः कश्चन इति गोशब्दस्य अर्थं स्वीकरोति। एवञ्च गोसदृशः इति अर्थं निश्चित्य गौः बाहिकः इत्यस्य गोसदृशः बाहिकः इति अर्थं निश्चिनोति। तर्हि कस्मिन् सन्दर्भे अयं गौणशब्दः इति, कस्मिन् सन्दर्भे अयं गौणलाक्षणिकः इति कस्मिन् सन्दर्भे श्रोता जानाति इति पृष्टे परिनिष्ठितस्य शब्दस्य अन्येन परिनिष्ठितेन शब्देन गौः इति शब्दस्य अन्येन बाहिकः इति शब्देन यदा सह प्रयोगः तदानीमेव लक्षणायाः अवसरः भवति।
तदानीमेव अयं गौणशब्दः इति निश्चयं भवति, ज्ञानं भवति। तर्हि परिनिष्ठितशब्दः परिनिष्ठितं पदम् इत्युक्ते प्रातिपदिककार्यं पदकार्यम् इति एतत् सर्वं जातम् इति किल अर्थः। पदकार्यं यदा परिसमाप्तं भवति तदानीमेव तत् परिनिष्ठितम् इति उच्यते। इतः परं तावत् शास्त्रप्रवृत्ति अयोग्यः अयं शब्दः। व्याकरणसूत्र प्रवृत्त्ययोग्यः प्रवृत्त्यविषयोऽयं शब्दः इति यदा भवति तदानीमेव सः परिनिष्ठितः इत्युच्यते। तर्हि परिनिष्ठितस्य शब्दस्य पदान्तरेण साकं प्रयोगे सति अन्वयादि अनुपपत्तौ सत्यामेव लक्षणा तेन गौणलक्षणा भवति इति कारणात् गौणलक्षणया गौणार्थस्य प्राप्त्यनन्तरमेव गौणमुख्ययोः उभयोः अपि अर्थयोः सम्भवः इति कारणात् प्रातिपदिककार्ये तावत् गौणत्वरूपस्य अर्थस्य प्राप्तिरेव नास्ति। यदा तावत् प्रातिपदिकम् आधारीकृत्य कार्यं क्रियते तदानीं गौणरूपस्य अर्थस्य अप्राप्तत्वात् यदा द्वौ अर्थौ प्राप्तौ तदानीमेव सा परिभाषा। प्रातिपदिककार्ये तावत् गौणार्थः अप्राप्तः इति कृत्वा इयं परिभाषा न प्रवर्तते। अत एव प्रातिपदिककार्ये न प्रवर्तते इति उक्तं। किं कारणम्? असम्भवात्। निषेधः न, प्रातिपदिककार्ये किमर्थं न प्रवर्तते इत्युक्ते असम्भवः इति तद्वदति। गौणेः अर्थे शब्दः प्रयुज्य परिनिष्ठितस्य पदान्तरेण सम्बन्धे हि गौरुबाहीकः इत्यादौ गौणत्वप्रतीतिः। कस्य? श्रोतुः गौणत्वप्रतीतिः। न तु प्रातिपदिकसंस्कारवेलायां यः तावत् प्रयोक्ता विद्यते सः प्रातिपदिकं संस्करोति। गो अम् इत्यवस्थायाम् अयं गोशब्दः चतुष्पात् पशुपरः एव इति तस्य अर्थज्ञानं विद्यते। अतः संस्कारवेलायां न तु प्रातिपदिकसंस्कारवेलायाम् एवञ्च प्रातिपदिकसंस्कारवेलायां लक्षणायाः प्रसक्तिरेव नास्ति इति कारणात् तत्र मुख्यार्थः एव प्राप्तः इति कारणात् गौणार्थः अप्राप्तः इति कारणात् गौणमुख्ययोः इति परिभाषायाः अप्राप्तत्वात् मुख्यार्थम् आदाय अन्तरङ्गं सर्वमपि कार्यं सः समापयति इति अन्तरङ्गत्वात् जातसंस्कारः। एवञ्च तस्मिन् सन्दर्भे मुख्यार्थम् आधारीकृत्य कार्यं भवति। जातसंस्कारः इत्युक्ते संस्काराः जाताः। गौः इत्युक्ते गोतोणित् इति सूत्रं विद्यते। तत्र गो इति शब्दः अस्ति सूत्रे श्रूयमाण गोशब्दस्य गोशब्दः एव अर्थः। कः गोशब्दः इत्युक्ते त्वया किमुक्तं? मुख्यः अपि गोशब्दः अस्ति, गौणः अपि गोशब्दः अस्ति। एवञ्च बाह्यिकपरः यः गौणः गोशब्दः तत्र तद्विषये तावत् प्रत्ययस्य तावत् निद्वद्भावः न भवति। पशुपरगोशब्दस्य एव निद्वद्भावः भवति इति अर्थं वर्णयितुं शक्नुमः। परन्तु प्रातिपदिककार्यं गो सु इत्यवस्थायां यदा प्रातिपदिककार्यं भवति तदानीं श्रोता तावत् गौर्बाहिकः इति प्रयोगं न शृणोति। एवञ्च तस्याम् अवस्थायाम् मुख्यार्थमादाय अन्तरङ्गसंस्काराः भवन्ति। तर्हि निद्वद्भावः गौः इति वृद्धिः एतत् सर्वं भवति। तदनन्तरं यदा गौः बाहिकः इत्यत्र प्रयुज्यते तत्र जातस्य संस्कारस्य तावत् बाधः कर्तुं न युज्यते इति तद्वदति। जातसंस्कार बाध अयोगः प्रातिपदिककार्ये प्रवृत्त्यभावे बीजम् इति एतावता समापयामः। श्रीगुरुभ्यो नमः।